श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं सप्तत्रिंशः सर्गः। नरवानरराजानौ सत्वायुसुतः कपिः जाम्बवान् वृक्षराजश्च राक्षसश्च विभीषणः अङ्गदो वालिपुत्रश्च सौमित्रिः शरभः कपिः सुषेण सहदायादो मैन्दो द्विविध एव च गजो गवाक्ष कुमुदो नलोथ पनसस्तता अमित्र विषयं प्राप्ता समवेता समर्थयन् इयं सा लक्ष्यते लंका पुरी रावण पालिता सासुरो गगन्धर्वैः सर्वैरपि सुदुर्जया कार्यसिद्धिं पुरस्कृत्य मन्त्रयद्वं विनिर्णये नित्यं सन्निहितो यत्र रावणो राक्षसाधिपः। अत तेषु ब्रुवाणेषु रावणावरजो ब्रवीत् वाक्यमग्राम्य पतवत् पुष्कलार्धं विभीषणः अनलः पनसश्चैव सम्पाति प्रमतिस्तता गत्वा लङ्कां ममामात्या पुरीं पुनरिहागताः भूत्वा वा शकुनयः सर्वे प्रविष्टाश्च निपोर्बलम् रिपोर्बलं भूत्वा शकुनयः सर्वे प्रविष्टाश्च रिपोर्बलं विधानं विहितं यच्च तद्दृष्ट्वा समुपस्थिताः संविधानं यथाहुस्ते रावणस्य दुरात्मनः राम तद् ब्रुवतः सर्वं याता तत्येन येन मे शृणु पूर्वं प्रहस्तः सबलो द्वारमासाद्य तिष्ठति दक्षिणं च महावीर्यो महापार्श्वमहोदरो इन्द्रजित् पश्चिमं द्वारं राक्षसै बहुभिर्वृतः पट्टिशासि धनुष् मद्भिः शूलमुद्गर पाणिभिः नानाप्रहरणैः शूरैरावृतो रावणात्मजः राक्षसानां सहस्रैस्तु बहुभिः शस्त्रपाणिभिः युक्तः परमसंविघ्नो राक्षसैः सह मन्त्रवेत् उत्तरं नगरद्वारं रावणः स्वयमास्थितः विरूपाक्षस्तु महता शूलमुद्गतधनुष्मता बलेन राक्षसैः सार्धं मध्यमं गुल्ममाश्रितः एतानिवं विधान् गुल्मान् लङ्काया समुदीक्ष्यते मामका मन्त्रिणः सर्वे शीघ्रं पुनरिहागताः राजानं दशसाहस्रं रशानामयुतं तथा हयानामयुते द्वे च साग्रां कोटिं च रक्षसाम् विक्रांता बलवन्तश्च संयुगेष्वाप वाततायिनः इष्टा राक्षसराजस्य नित्येयमेव नित्यमेते निशाचराः एकैकस्यात्र युद्धार्थे राक्षसस्य निशाम्पते परिवारसहस्राणां सहस्रमुपतिष्ठति एतां प्रवृत्तिं लङ्कायां मन्त्रियो प्रोक्तां विभीषणः एवमुक्त्वा महाबाहु राक्षसांस्तान् अदर्शयन् लङ्कायां सचिवैः सर्वं रामाय प्रत्यवेदयत् रामं कमलपत्राक्षम् इदम् उत्तरम् अब्रवीत् रावणावरज श्रीमान् रामप्रियचिकीर्षया कुबेरं तु यदा राम रावणः प्रतियुध्यसि युध्यति षष्टिशतसहस्राणि तदा नियान्ति निर्यान्ति राक्षसाः षष्टिशतसहस्राणि तदा निर्यान्ति राक्षसाः पराक्रमेण वीर्येण तेजसा सत्त्वगौरवान् सदृशा ह्यत्र दर्पेण रावणस्य दुरात्मनः अत्र अन्युर्न कर्तव्यः कोपये त्वां न भीषये समर्थो ह्यसि वीर्येण सुराणामपि निग्रहे तद्भवां
चतुरङ्गेण बलेन महता वृतं व्यूहेयं व्यूहेतं वानरानीकं निर्मातिष्यसि रावणं रावणावरजे वाक्यम् एवं ब्रुवति राघवः शत्रूणां प्रतिघातार्थम् इदं वचनमब्रवीत् पूर्वद्वारं तु लङ्काया नीलो वानरपुङ्गवः प्रहस्तं प्रति योद्धा स्याद्वानरैर्बहुभिर्वृतः अङ्गदो वालिपुत्रस्तु बलेन महता वृतः दाक्षिणे बाधतां द्वारे महापार्श्वमहोदरो हनुमान् पार्श्विमद्वारं निष्पीड्य पुनः पवनात्मजः प्रविशत् प्रमेयात्मा बहुभिः कपिभिर्वृतः दैत्यदानवसङ्घानां ऋषीणां च महात्मनां विप्रकारप्रियक्षुद्रो वरदानबलान्वितः परिक्रमति यः सर्वान् लोकान् सन्तापयन् प्रजाः तस्याहं राक्षसेन्द्रस्य स्वयमेव वधे धृतः उत्तरं नगर द्वारम् अहं सौमित्रिणा सह निपीड्य विप्रवेक्ष्यामि सबलो यत्र रावणः वानरेन्द्रश्च बलवान् ऋक्षराजश्च वीर्यवान् राक्षसेन्द्रान् उजश्चैव गुल्मे भवतु मध्य मे न चैव मानुषं रूपं कार्यं हरिभिराहवे एषा भवतु न संज्ञा युद्धेऽस्मिन् वानरे बले वानरायेव वश्चग्नं स्वजनेऽस्मिन् भविष्यति वयं तु मानुषेणेव सप्तयोत्स्यामहे परान् अहमेव सह भ्रात्रा लक्ष्मणेन महौजसा आत्मना पञ्चमश्चायं सखा मम विभीषणः स रामकृत्य सिद्ध्यर्थम् एवमुक्त्वा विभीषणं सुवेलारोहणे बुद्धिं चकारमतिमान् प्रभुः रमणीय परं दृष्ट्वा सुवेलस्य गिरेस्थटं ततस्तु रामो महता बलेन प्रच्छाद्य सर्वां पृथिवीं महात्मा प्रहृष्टरूपो बिजगाम लङ्कां कृत्वा मतिं सोरिवधे महात्मा। इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे सप्तत्रिंशः सर्गः।